ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। या तैषु शिवतमा शिवं बभूवते धनुः। शिवा शरव्याया तवतया नो रुद्रमृडया। या ते रुद्र शिवा तनोरघोरा पापकाशिनी। तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः। यामिषं गिरिशन्तहस्ते बिभर्षस्तवे। शिवाङ्गिरित्रतां कुरु माहि गुप्सेः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्चावधामसि। यथा नः सर्वमिज्जगद यक्ष्मगु सुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्यो भिषग्। अहेगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असौ व्यस्ताम्रो अरुण उत भभ्रः सुमङ्गलः। ये क्षेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशागुं हेड ईमहे। असव्यो वसर्पति नीलग्रीवो विलोहितः। उतैनन् गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो गणन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरार्नियोर्ज्याम्। याश्च ते हस्त इषवः पराता भगवो वप। अवदध्य धनुस्त्वगुं सहस्राक्षसते शुधे। निशीर्यशल्यानां मुखा शिवो नः सुमना भव। विध्यन्धनः कपर्दिनो विशल्यो भानवागुम् उत। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। या ते हेतुर्मेढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्मम यक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मा वृणक्तु विश्वतः। अथो य इषुधिस्तवारे अस्मन्निदेहितम्।